स्वराः त्रयोदशस्वराः व्यञ्जनानि त्रयस्त्रिंशत् व्यञ्जनानि। के के अत्र तत्र स्थानानि कुत्र सन्ति? अक्षराणां स्थानानि, स्वराणां व्यञ्जनानां च स्थानानि कुत्र कुत्र भवन्ति इति स्थूलतया परिचयः अभवत्। तत्र स्थानं करणं प्रयत्नः इति त्रयविधविषयाः विद्यन्ते। अत्र त्रिविधाः। अत्र स्थानम् इत्युक्ते स्थानं तथा करणम् इत्यस्य विषये चर्चा जाता पूर्वं। स्थानं करणम् इत्युक्ते इन्स्ट्रुमेण्ट्, साधनमस्ति, यथा जिह्वा भवति अथवा ओष्ठः। जिह्वायाः स्पर्शनं कुत्र भवति? जिह्वा करणं भवति। अनन्तरं तत्र स्पर्शनं कुत्र, मुखस्य अन्तः कुत्र भवति? तत् स्थानमिति उच्यते, पोजिशन्। अत्र मुख्यतः व्यञ्जनेषु स्पर्शनं स्पष्टतया जायते। स्पष्टमस्ति। तत्र व्यञ्जनानाम् उच्चारणकाले स्पर्शः कुत्र भवति इति स्पष्टतया ज्ञायते। यथा ककार कवर्गस्य उच्चारणं, तस्य स्थानं भवति कण्ठः। चकारस्य चवर्गस्य उच्चारणस्थानं कुत्र भवति? तालु। अत्र दृश्यते किल, पर्पल् कलर्। अनन्तरं टकारस्य स्थानं कुत्र भवति? मूर्धा। तालु भवेत्। तालु नपुंसकलिङ्गशब्दः। अनन्तरं टकारस्य मूर्धा, अनन्तरं तकारस्य दन्तः, पकारस्य किं भवति? ओष्ठस्थानमस्ति, परन्तु तस्य करणमपि ओष्ठः। करणम् इत्युक्ते साधनं। तत्र जिह्वायाः प्रयोजनं नास्ति, पात्रं नास्ति, केवलम् ओष्ठयोः साहाय्येन पवर्गस्य अक्षराणां वर्णानाम् उच्चारणं क्रियते। अनन्तरं यरलवशषसः तेषां किं भवति? यरलवाः यकारस्य कुत्र स्थानम्? अत्र ककारादारभ्य कवर्ग चवर्ग टवर्ग तवर्ग पवर्ग, ककारादारभ्य मकारपर्यन्तम् एतेषां का संज्ञा अस्ति? स्पृष्टाः इति। स्पृष्टाः इति उक्तम्। स्पृष्ट मीन्स् दे आर् काण्टाक्ट्स्। आङ्ग्लभाषायां काण्टाक्ट्स् इत्युच्यते। काण्टाक्ट्स् मीन्स् काण्टाक्ट् लेटर्, दे नीड् काण्टाक्ट् of karanam with the at the position. Karanam at the position, sparshanam bhavati, पूर्णतया स्पर्शनं भवति इति। एते वर्णाः स्पृष्टाः इत्युच्यन्ते। अनन्तरं यकार लकार वकार वकाराः कीदृशाः सन्ति? यकारस्य स्थानं तालु, यथा इकारस्यापि स्थानं तालु अस्ति। अनन्तरं रेफस्य र इति वर्णस्य रेफस्य स्थानं मूर्धा, एवमेव अस्ति मूर्धा। अनन्तरं लकारस्य स्थानं दन्तः, वकारस्य ओष्ठः। व यरलव इति अस्ति, परन्तु यरलव एतेषां स्पर्शः पूर्णतया न भवति इति किम् उच्यते? ईषद् स्पृष्टाः। एते वर्णाः ईषद् स्पृष्टाः। शषसः एतेषां का स्थितिः? शकारस्य स्थानं तालु,
शङ्करश यदस्ति तस्य स्थानं तालु, षकारस्य स्थानं ष इति मूर्धा, षण्मुखश इति मूर्धा, स इति इत्यस्य स्थानं दन्तः, हकारस्य स्थानं कण्ठः इति विभागः। अत्रापि शशसः अत्र विशेषः कः? एते वर्णाः ऊष्माणः ऊष्मा अत्र उष्णवायुः निर्गच्छति एतेषाम् उच्चारणकाले इति एते ऊष्मवर्णाः सन्ति। इतोपि ऊष्मवर्णा एकः प्रश्नः, हकार अक्षरस्य कण्ठः स्थानमस्ति? कण्ठ स्वरस्य अथवा व्यञ्जनस्य? स्वरस्य किम्? स्वरस्य उष्ण अक्षरस्य कण्ठः अस्ति। कण्ठः तस्य अकूहविसर्जनीयानां कण्ठः इति यत् वाक्यमस्ति खलु, अकूहविसर्जनीयानां कण्ठः इत्युक्ते किम्? अकारस्य यदि स्वरवर्णः अस्ति यत्र अकारः इति अजः इति वदामः, अजः अव्ययम्, तत्र अकारः यदस्ति तस्य स्थानं कण्ठः, यथा अकूहविसर्जनीयानां कण्ठः, अकारः कण्ठ्यवर्णः, कू इत्युक्ते कवर्गः, कवर्गस्य वर्णानामपि स्थानं कण्ठः, अकूह तत्रापि हकारः आगतः, अत्र अन्तिमवर्णः अस्ति व्यञ्जनेषु हकारः कण्ठ्यः। अनन्तरं विसर्जनीयः, अत्र विसर्गः, विसर्जनीय इत्युक्ते विसर्गः, अत्र अनुस्वारविसर्गः, तयोः अपि स्थानं न, तयोः अपि न, केवलं विसर्गस्य विसर्जनीयस्य स्थानं कण्ठः इति। इदानीं हकारस्य विषये सूत्रं किम् अस्ति? एकवारं पुनः सूत्रं वदतु। अकुह विसर्जनीयानां कण्ठः। धन्यवादः। तथैव सन्ति सर्वेषाम्। इदानीं सम्पूर्णं प्रायः न स्मरामि। इचु यशानां तालु इति द्वितीयम् अस्ति वाक्यं, इति मूर्धा विषये अपि अस्ति। चिन्ता मास्तु, अनन्तरं तद् पुस्तकमस्ति चेत्, मम पुस्तकमस्ति चेत् अस्ति तस्। किं पुस्तकं? शीर्षकः कः अस्ति? शीर्षकमासीत् शिक्षाबोधः। शिक्षाबोधः, ओके। अस्ति, अत्रैव अस्ति। इचोयशानां तालु ऋटुरसाणां मूर्धा, ऋतुलसानां दन्ताः, अनन्तरम् उपध्मानीयानाम् ओष्ठौ, उपूपध्मानीयानाम् ओष्ठौ, यमगणनानां नासिका च, एदतोः कण्ठतालु, ओदवतोः कण्ठोष्ठं, जिह्वामूलीयस्य जिह्वामूलं, नासिकानुस्वारस्य इति सन्ति वाक्यानि। पश्यन्तु, यरालव सर्वत्र उपलभ्यन्ते। यरालव शशस, अत्र ककारादारभ्य मकारपर्यन्तं स्पृष्टाः इत्युक्ते किं तत् पश्यामः। अनन्तरं यरलवाः ईषत् स्पृष्टाः, शशसः वर्णाः ईषद् विवृताः।
ईषद् विवृतः इत्युक्ते ये ईषत् स्पृष्टाः सन्ति, यरलव एते ईषत् स्पृष्टाः सन्ति, तेषां तौल्येन यदा ताभ्यामपि अधिक अवकाशः आवश्यकः। अतः शशसः इतोपि विवृत इत्युक्ते अवकाशः अधिकः भवति। तत्र कयोर्मध्ये अवकाशः जिह्वा तथा स्थानं, यत् तत्र स्थानमस्ति, शकारस्य स्थानमस्ति तालु, शकारस्य उच्चारणस्थले काले जिह्वायाः उपरितनभागः अनन्तरं तालुभागः यदस्ति तयोर्मध्ये अवकाशः अधिकः भवति यकारस्य उच्चारणपेक्षया इति अर्थः। यकारस्यापि स्थानं तालु एव, इकारस्यापि स्थानं, शकारस्यापि तालु, चकारस्यापि तालु। अत्र भेदः कः? चकारस्य उच्चारणस्थाने काले सम्पूर्ण स्पर्शनं, यकारस्य उच्चारणकाले किञ्चित् अधिकः अवकाशः, किञ्चित् अवकाशः, अनन्तरं शकारस्य उच्चारणस्थले काले ततोपि अधिकः अवकाशः, इकारस्य काले स्पर्शनं नास्ति, बहु दूरं, परन्तु तत् समीपे गच्छति। इकारस्य उच्चारणकाले तस्य उपरितनभागः तालु पर्यन्तं सम्पूर्णं न गच्छति, किञ्चित् उपरि उद्गच्छति, परन्तु स्पर्शनं तु न भवति, बहु दूरं भवति, बहु दूरं भवति इ इति। ततोपि समीपं शकारः, ततोपि समीपं यकारः, ततोपि समीपं स्पर्शनं चकारः इति व्यवस्था। अवगतं शुभा महोदय, कृष्ण महोदय, अवगतम् इदानीं पर्यन्तं? प्रश्नः अस्ति, पृच्छतु कृपया। इदानीं पर्यन्तं पुनरावर्तनमपि भवति। इदानीं ऋ इत्येष ऋ विषये, स्वराणां विषये अकार अका आ इ उ इति सुलभ उच्चारणे सुलभमस्ति। केवलं मात्रा व्यत्यासः भवति तत्र। मात्रा इत्युक्ते कालः, उच्चारणकालः इति मात्रा इत्युच्यते। अकारस्य उच्चारणकाले यः कालः आवश्यकः तस्य नाम भवति, परिमाणः भवति एकमात्रा इति। एकमात्रा इत्युक्ते सेकेण्ड्, मिनिट् इति नास्ति, केवलं तत्तु सापेक्षकालः अस्ति। इट्स् रिलेटिव् टाइम। So someone I can be pronouncing it as like a you can pronounce it as but generally इति सामान्यतः उत्सर्गतया उच्चारणं भवेत् इति। इति उच्चारणं यथा पदेषु भवन्ति, यथा गणपतिः अस्ति, तत्रापि अकारः अस्ति मध्ये, केवलम् अकारः स्वातन्त्र्येण एव उच्चारणीयमिति न, तत् स्वराणां स्वातन्त्र्येण पृथक् उच्चारणम् एव भवेत् इति नास्ति। स्वराणाम् उच्चारणं व्यञ्जनसहितमपि भवति खलु। यथा ग क यदत्र लिखितमस्ति क ख इति, अत्र सर्वत्र व्यञ्जनम् अस्ति एव, तत्र अन्तर्गतः स्वरः अन्तर्गतः अस्ति। व्यञ्जनं प्लस् स्वरः, क इत्युक्ते किं? व्यञ्जनं क प्लस् स्वरः। केवलं व्यञ्जनानाम् उच्चारणं कर्तुं न शक्यते, तत्र स्वराणां योजनम् आवश्यकमेव भवति। क क क ख ग इति। यतोहि वाक्येषु पदेषु कदाचित् अन्तिमवर्णः
किं भवति व्यञ्जनं भवति यथा वणिक् अस्ति वणिज् अस्ति दिक् अस्ति एते अनुष्टुप् अस्ति एतेषां वर्णानाम् अत्र पदानाम् अन्त्यवर्णः व्यञ्जनाक्षरमस्ति परन्तु व्यञ्जनाक्षरं सम्पूर्णतया व्यञ्जनरूपेण वक्तुं न शक्यम् व्यञ्जनरूपेण तत्र किञ्चित् ईषत् बहु ईषत् स्वराणां योजनेन एव तस्य व्यञ्जनस्य अभिव्यक्तिः भवति व्यञ्जनस्य उच्चारणं तदा एव शक्यं यदा स्वरस्य योजनं कस्यचित् स्वरस्य योजनं भवति तत्र अन्यथा न शक्यं भवति इति एकः विषयः। अनन्तरम् अ आ इ ई उ ऊ इति अस्ति अकारस्य उच्चारणकालः एकमात्रा अनन्तरं तस्य एव कालं द्विगुणम् इत्युक्ते डबल् कुर्मश्चेत् तदा द्विमात्रा इति भवति। सः उच्चारणकालः आकारस्य उच्चारणे अपेक्षितः अस्ति यथा अकारस्य उच्चारणकालः एकमात्रा तदा तस्य द्विगुणः कालः आकारस्य उच्चारणे अपेक्षितः अ आ इति। अनन्तरं तथैव इकारस्य उच्चारणकालः एकमात्रा ईकारस्य दीर्घ ईकारस्य उच्चारणकालः मात्राद्वयम् अनन्तरम् उकारस्य उच्चारणकालः एकमात्रा ऊकारस्य उच्चारणकालः द्विमात्रा स्वतन्त्रम् उच्चारणं भवतु अथवा पदे यद्यपि एते सुराः न्यस्ता भवन्ति तत्रापि तथैव नियमः यथा यथा कुत्र गणपति अस्ति ग तत्रापि अकारस्य उच्चारणकालः एकमात्रा अकारस्य उच्चारणकालः एकमात्रा ति इति तत्र इकारस्य उच्चारणकालः एकमात्रा नदी अत्र अस्ति नकारस्य तत्र अन्त्यवर्णः अस्ति नकारे कति वर्णाः सन्ति केवलं न इति उच्चारयामश्चेत् नदी अस्मिन् पदे कति वर्णाः सन्ति नदी अत्र आहत्य कति वर्णाः सन्ति नदी इत्यस्मिन् पदे चत्वारः वर्णाः सन्ति न प्लस् अ प्लस् द प्लस् इ नदी तत्र अकारस्यापि एकमात्रा दीर्घ ईकारस्य पुनः मात्राद्वयं भवति इदानीं ऋकारस्य उच्चारणं कथं करणीयं ऋकारस्य स्थानमस्ति मूर्धा अत्र ह्रस्वरकारः अस्ति मूर्ध्वा स्थानमस्ति मूर्धा तत्र उच्चारणं कथं करणीयम् अत्र रेफः र इति उच्चारणं न भवेत् यतोहि अयं वर्णः विवृतः अस्ति तत्र स्पर्शनं न भवेदेव रेफस्य उच्चारणकाले ईशस्पृष्टः रेफः ईशस्पृष्टः तत्र किञ्चित् स्पर्शनं भवति सम्पूर्णस्पर्शनं नास्ति यथा वयं वदामः राजा इति राजा तत्र र इति सम्पूर्णस्पर्शनं न शक्यमस्ति र इति किञ्चिदेव स्पर्शनं भवति इति ईशस्पृष्टः रेफः परन्तु ऋ इति यदस्ति वर्णः सः वर्णः तु विवृतः तत्र इतोपि अधिकः अवकाशः मध्ये भवेत् कस्य मध्ये जिह्वा तथा पुनः मूर्धा यदस्ति मूर्धा इत्युक्ते मूर्धास्थानं मूर्धास्थाने कस्य वर्णस्य स्थानमस्ति मूर्धा कस्य वर्णस्य स्थानः मूर्धा इति अत्र
ककारस्य स्थानं किम्? कंठ। चकारस्य तालु। तालु। टकारस्य मूर्धा। मूर्धा। टवर्गस्य मूर्धा अस्ति। तथैव रेफस्यापि मूर्धा अस्ति। पुनः टवर्गस्य स्पर्शनं पूर्णमस्ति, परन्तु रेफस्य ईशस्पृष्टः ऋकारस्य स्पर्शनं न भवेत् सम्पूर्ण। परन्तु तथापि तत्र मूर्धा अस्ति इति कारणात् रेफ इव श्रूयते। तत्र किञ्चित् ऋकारस्य उच्चारणकाले रेफ इव श्रूयते, परन्तु रेफ नास्ति, ऋ इति भवेत् इति पूर्वं चर्चा जाता। पुनः स्मरणार्थं ऋ इत्यापि ऋ इति वदेत्, ऋ इति न वदेयुः। अनन्तरम् इदानीम् अनुस्वारस्य विसर्गस्य विषये अत्र उच्चारणं कथं भवति, अनुस्वारस्य उच्चारणं कथम्, अनुस्वारः तथा अनुस्वारस्य सानुस्वारं पदमेकम् उच्यताम्। अनुस्वारसहितं पदं किमस्ति? उदाहरणं ददातु। परम। हाँ? परम, अपरम, परम। हाँ, एवं। पुस्तकम। हाँ, इदानीम् अन्यत् वदामि। अत्र प प भ भ म इति पवर्गः अस्ति। तत्र अन्तिमवर्णः अस्ति म इति। तत्र मकारस्य म अकारं विहाय केवलं व्यञ्जनं यदस्ति म इति, म व्यञ्जनं तत् मकार इति यदि वदामः तस्य अर्थः केवलं व्यञ्जनमेव। मकारः इत्युक्ते केवलं व्यञ्जनं म, तत्र अकारः न भवति। मकारः यदि वदामि तदा, तर्हि मकारसहितं पदस्य उदाहरणं वदतु। मकारसहितम् अनुस्वार वदतु। मित्रं, पुस्तकं। तदा अनुस्वारस्य उदाहरणमपि समानमेव आसीत्, पुस्तकम् इति। एवं पुस्तकं। तर्हि मकारस्य उदाहरणे तत्र अनुस्वारस्य उदाहरणे को भेदः? मात्राकाल इति नास्ति। तत्र अनुस्वारस्य उच्चारणं भिन्नमेव अस्ति। तत्र तस्य अत्र पुनः स्थानं परिशीलयतु। स्थानं किम् अस्ति एतयोः? अत्र मकारस्य स्थानं किम् आसीत्? किमस्ति मकारस्य स्थानम्? ओष्ठः। स्थानम् ओष्ठवर्णः। तत्र म इति वदामश्चेत् ओष्ठः आवश्यकः। अनन्तरं किम् आवश्यकम्? अनन्तरम् अन्यत् केवलम् ओष्ठयोः मेलनेन मकारस्य उच्चारणं भवति किं चिन्तयतु। तर्हि पकारस्य उच्चारणस्थानमपि मकारः ओष्ठः, फकारस्यापि ओष्ठः, बकारस्य ओष्ठः, भकारस्य अपि ओष्ठः, मकारस्य ओष्ठः। तर्हि अत्र भेदः कथं वयं जानीमः? प फ भ भ म अनयोः एतयोः एतेषाम् उच्चारणं इदानीं पश्यन्तु। इदानीं प्रयत्नः इति यदत्र लिखितमस्ति, प्रयत्नः तृतीयः बिन्दुः अस्ति। अत्र प्रयत्नः खलु। प्रथममस्ति स्थानं, द्वितीयं करणं, तृतीयम् अत्र प्रयत्नः इति लिखितमस्ति। स्थानं करणं विषये अत्र ज्ञानं जातं खलु। प्रयत्नं कुत्र लिखितमस्ति? अत्र न शेर् न भवति। स्लैड् मध्ये नास्ति, अतः दृष्टवान्। तो तृतीयः
बिन्दुः प्रयत्नः अस्ति। इदानीं ओके तृतीयः बिन्दुः प्रथमं स्थानं करणं विषये ज्ञानम् इदानीं स्पष्टमस्ति खलु। तत् तेषां तयोः विषये स्थानम् इत्युक्ते किं, करणम् इत्युक्ते किम्, इस् दट् क्लियर्? आम् हा, इदानीं प्रयत्नः इत्युक्ते किं? प्रयत्नः इत्युक्ते इदानीं ज्ञानं जातमस्ति, अत्र पश्यन्तु। एफर्ट् इत्युक्ते अत्र प्रयत्नः अथवा प्रयतनं। स्पृष्ट ईषत्स्पृष्ट ईषत् विवृत इति इदानीमेव अस्माकं ज्ञानं जातमस्ति। स्पृष्ट इत्युक्ते किं? सम्पूर्णस्पर्शनं भवति तत् स्पृष्टप्रयत्नः इति अस्ति, प्रयत्नः। अनन्तरम् ईषत्स्पृष्ट इत्युक्ते किञ्चित् स्पर्शनं भवति, तत् ईषत्स्पृष्ट प्रयत्नः। एते सर्वे प्रयत्नाः सन्ति। प्रयत्न इस् एफर्ट्, यू हेव् टु पुट् द एफर्ट्, रैट्? एण्ड् देन् अनन्तरं स्लैट् केवलं स्थानं तथा करणयोः तत्र पात्रं नास्ति। पात्रमपि तयोः अपि अस्ति, परन्तु प्रयत्नः अपि आवश्यकः। स्पृष्टः ईषत्स्पृष्टः विवृतः ईषत्विवृतः इति ईषत्विवृतः। अनन्तरं विवृताः वर्णाः के सन्ति? स्वराः विवृतवर्णाः। तत्र बहु दूरं आवश्यकं तत्र। अनन्तरं संवृत इति अस्ति, अनन्तरं पश्यामः संवृत इति। संवृत वस्तुतः संवृत इत्युक्ते अकारः यदस्ति, अकारः प्रथमस्वरः अकारः यदि पदे प्रयोगे भवति, प्रयोगे इत्युक्ते वयं किमपि पदं चिन्तयतु, यथा गणपतिः अस्ति, नदी अस्ति, अथवा अजः अस्ति। तत्र केवलं तत्र अकारः यदा पदे भवति, प्रयोगे भवति, भाषायां भवति, तदा तस्य संवृतत्वं भवति। इत्युक्ते पश्यन्तु, केवलं पृथक् स्वतन्त्रतया यदि अकारस्य उच्चारणं भवति, केवलम् अ इति वदामः, उच्चारणं कृत्वा तत्र पश्यन्तु कथं भवति। केवलम् अ इति वदामः, अनन्तरं गण इति वदामः, तत्र किं भवति? किञ्चित् विवृतं भवति। अनन्तरं स्पर्शनम् उभयोः अपि नास्ति। यथा वयं गण इति वदामः, परन्तु केवलम् अ इति वदामः। स्पर्शः तु अकारस्य उच्चारणकाले स्पर्शनं नास्ति। व्यञ्जनं ग इति व्यञ्जनमस्ति, तत्तु भिन्नः। गकारः किं भवति? ग इति उच्चारणकाले आदौ गकारस्य उच्चारणं भवति। ग इति कण्ठस्थाने भवति। गकारस्य अनन्तरम् अकारस्य उच्चारणं यद् भवति, अकारस्य उच्चारणमपि कण्ठः एव, अस्तु। परन्तु अन्यत् पश्यतु, अन्यत् यथा व्यञ्जनमस्ति, नदी अस्ति, तदा किं भवति? न इति यदा उच्चारणं भवति, न केवलं न इति उच्चारणं कुर्मः, तदा प्रथमवर्णः कः अस्ति? न इति व्यञ्जनं। नकारस्य व्यञ्जनं, तत्र स्थानं किम्? दन्तः। नकारस्य उच्चारणं दन्तः, अनन्तरं तत्र व्यञ्जनम्, अनन्तरम् अ अस्ति खलु। नदी मध्ये न इत्यत्र तत्र अ न प्लस् अ अस्ति। नकारः दन्त्यः, अनन्तरम् अकारः कुत्र भवति? स्थानं कण्ठः। अकुहविसर्जनीयानां कण्ठः। अकारस्य तु कण्ठः, परन्तु तत्पूर्वं नकारः दन्तः। तत्तु किम व्यञ्जनस्य स्थानं कुत्रापि भवतु, परन्तु तदनन्तरं ये स्वराः सन्ति, तेषां तु स्थानं
यथायोग्यं भवति एव, तेषां स्थानं भिन्न भिन्नं भवति। यथा नी नी इति वदामः, आदौ नकारः दन्त्यः, अनन्तरम् इ इति कुत्र भवति स्थानं तालु। नी इति वदामः, आदौ दन्तः न, अनन्तरम् इ इति तालु इति भवति तत्र। तथैव इदानीं ग इति वदामः, ग ग गण यदा प्रयोगः भवति, गण गण ग, तदा तत्र गकारः आदौ भवति, अनन्तरं यः अकारः उच्यते तदा तस्मिन् काले अस्माकं मुखस्य स्थितिः कथं भवति? मुखस्य स्थितिः, it is little bit closer if you look at the lips. Gana, g, gana, gana, little bit closer compared to kevalam just say and g. So when we say yada akarasya uच्चारणं भवति तदा ओष्ठयोः मध्ये अधिकः अवकाशः भवति। ओके, केवलं only वदामः, they are little bit wide open, right? But when we say ga, they come little closer. So that is the difference here, the effort, prayatnah. So vivruta samvrutayoh madhye, both samvruta means they are the oshtha is little closer when is used in a pada, in any pada, any word. But if it is used independently, just separately then it becomes vivruta. So actually number 5 here, number 5 is only the letter a. There is no other letter in this number 5 category. Number 5 category, there is only swatantra sorry, not swatantra. There is only the which is used in a pada. But that is the only letter in the category 5 here. But in number 4, all the swaras are there, including the swatantra. Okay. But if that is used in a pada, then it becomes a samvruta. Okay. Because the oshthas or the gap between the lips is bit less when we compare to when we use the separately, independently. Okay, so number 5 has only one letter when it is used in a pada. Otherwise, when is used in independently, and all other swaras are in category 4, vivruta. Anantaram sprushta, ishad vivrutam to janima heva. So these are the prayatna. Now prayatnaha api dvividhaha. Prayatnaha api dvividhaha, dviprakarakaha. There are two types of prayatnas. One is, this is the primary or internal effort. The other one is called the external effort. Primary or abhyantara prayatnaha iti uchyate. So this primary one is abhyantara prayatnaha, and the other one we are going to see is the bahya prayatnaha, or external, you can call it external effort or secondary effort. So what is the difference here? We will see that. So bahya prayatnaha, abhyantara prayatnaha. This is very important. This prayatna is clear now. Primary. Sprushta, ishas sprushta, ishat vivruta, samvruta. Okay. So sprushta, ishas sprushta, ishat vivruta, these are the vyanjanas. Okay. This is the effort required for the vyanjanas, and vivruta, samvruta, this is the effort required for the swaras. Right? Actually, but actually all the swaras are vivrutas, but akaraha padaprayoge samvrutah bhavati. Now, what is secondary effort or the bahya prayatnaha iti vadamaha? Now,
Actually, अत्र चित्रं वर्तते. So वायोः मार्गः कथं भवति उच्चारणकाले? वायुः कुतः आगच्छति? मुखात् बहिः आगच्छति, परन्तु ततः पूर्वः बहिः, परन्तु ततः पूर्वं कुतः तस्य मूलं कुत्र भवति? उद्भवः, तत्र तस्य जन्म कुत्र भवति? वायोः कंठ, परन्तु ततः अधः भागे, ततो पूर्वमपि. सो वस्तुतः अस्माकं शास्त्रे अपि अस्य बहु विस्तारेण विवरणं कृतमस्ति. तत्र अस्माकं मूलाधारे तस्य मूलतः पदस्य अथवा वर्णस्य उत्पत्तिः तत्र भवति, मूलात् अस्माकम् उदरभागे. तदनन्तरं बहिः आगच्छति, प्राणवायुः भवति. तदिति शास्त्रविषयः अस्ति. तत्र शास्त्रे इत्युक्ते सैन्स् एव, तत्र विज्ञानमेव अस्ति. तत् प्राणशक्तिः अस्ति, अनन्तरं प्राणशक्तिः तस्य अस्माकं बुद्धिः, तस्य इच्छा भवेत्, तत्र मनः भवेत् उच्चारणस्य, कस्य वर्णस्य उच्चारणं भवेत् इति. अनन्तरं हृदयाकाशे आगच्छति, हृदयाकाशात् कण्ठस्थानं प्राप्नोति, कण्ठस्थानात् अनन्तरं तस्य अभिव्यक्तिः भवति. कण्ठपर्यन्तं तस्य अभिव्यक्तिः न भवति, सूक्ष्मरूपेण भवति. ध्वनिः अन्तर्भागे, अस्माकम् अन्तर्भागे ध्वनिः आदौ बहु सूक्ष्मरूपेण तस्य उद्गमः भवति. अनन्तरं यदा कण्ठस्थानं प्राप्नोति तदा बहिः आगन्तुं वायोः तत्र साहाय्यं भवति. अनन्तरं तस्य अभिव्यक्तिः भवति इति मार्गः, वायुमार्गः. इदानीं वायुः यदा कण्ठस्थाने भवति, अनन्तरं मुखस्थाने आगच्छति खलु. अत्र उपरि, अत्र पर्पल्, अत्र वर्णयुताः ये अत्र बिन्दवः दर्शिताः सन्ति, रक्तवर्ण सर्वम् अस्ति. तत् सः भागः कुत्र अस्ति? मुखभागः. मुखभागः मीन्स् that is the just before the air comes out of our lips, right? Comes out of the mouth. Just before the air comes out of the mouth, what is the portion of the mouth here? That is where we eat, right? Where we take the food. जुह्वा अस्ति, जुह्वा यत्र अस्ति सः भागः किमस्ति? भागः मुखभागे अस्ति. So we call it the मुखभाग, मुखबिलम् इति उच्यते. बिलम means the cavity, cavity of the mouth there. So there, whatever effort is done at that part, in that part is called the abhyantara prayatnah. Okay, मुखस्य एतस्मिन् भागे means where the juhva is present. In that part, whatever effort is done, that is called the abhyantara prayatnah. So you saw that the sprushta prayatnah, ishad sprushta prayatnah, ishad vivrta prayatnah, these are all done by what? These are all done by juhva. And these are done where? At what part of the mouth? In this part, where the juhva is there, juhva or the lips. So that is the part of the mouth which we use just before throwing out the varna, just before the varna comes out, just before the letter comes out, we use this part. So whatever effort is done inside this part by the juhva or the lips is called the abhyantara prayatna, because it is in this part of the mouth. Okay? This is important. Remember this. And now, what is the bahya prayatna? Bahya prayatna is the effort made outside this part of the mouth. Okay. Now, outside means do not see what
No, I'm not pointing because you can't see it. I'm just talking. So this part of the mouth you see here, but I hope you understand what part I'm trying to say, right? Where the jufa is There there, is a green color. no green or anything, all this, So under all red color. no everything, green, red, Okay, all. blue, everything, all this part, because we use this part, because we already saw that, because we use the jufa, the back side of the jufa to touch the kantha for the to bring out the kakara, kantha varnaha, and we use the top part of the jufa, यत् कुत्र स्पर्शनं भवति तालुभागे, तदा तालव्य चकारादीनाम् उच्चारणं भवति, अनन्तरं मूर्धन्यानामपि तथैव उच्चारणं भवति तत्र, इति एतत् सर्वं दृष्टं. So all this effort प्रयत्नः अस्मिन् भागे एव क्रियते. All this entire portion, whatever is shown here. Now that is why the prayatnas which we have seen, the sprishta, ishat sprishta, ishat vivrita, and vivrita. Samvrita. Samvrita and vivrita also. Vivrita. All these are called Vivrita, Samvrita. Vivrita, Samvrita, all these, whatever we have, those 5 categories we have studied, all these efforts are called abhyantara prayatna, because they happen in this portion of the mouth. Okay? In this portion means starting from the back of the tongue until the lips, complete. Okay? Idanim bahya prayatna, which translates to external effort. Okay? Bahya prayatna. What is that meaning? Now, bahya prayatna means external, so we should not be confused with the saying that the word bahya prayatna. Bahya prayatna means not outside the mouth. Okay? Not outside the mouth. It means outside this part of the mouth. Okay? Outside this part of the mouth. Huh? Outside this part of the mouth. Outside this part means what? Outside the part of the mouth where the internal effort is taking place. Okay? So internal effort is taking place from the back side of the tongue till the lips, the entire place. In that entire place, the abhyantara prayatna or internal effort is taking place. Now, whatever effort takes place outside this part is called bahya prayatna. That means this part of the effort takes place even before this kantha. Not after the varna is pronounced. Not uchcharana kalanantaram prayatna iti nasti bahya abhyantara. Means after, suppose when you are saying ka, kha, anything, once it is pronounced, okay, then it is gone. Then there is no point in talking about the prayatna. Okay. So before it comes to this part, in the kantha, so kanthasthane, if you hold your kantha with your fingers, hastena, with your hastena, so in that part inside, deep inside, there is some effort happening, correct? Navagatam? Yes, ma'am. Before even it reaches the backside of the tongue, vayu, the air, before it reaches the backside of the tongue, even before that, deep in the kantha, there is some effort happening, right? What is the effort? The muscles are moving there, right? And there is a voice box there, and they are all hitting the voice box. So that is also effort. And this part of the body, or this part of the voice apparatus, is not in the
mouth where our jihva lies, where our tongue lies. This is much before that, correct? Right. Yeah. So that is the difference. So bahya prayatnah तथा आभ्यंतर प्रयत्नयोः कुत्र कुत्र भवतः प्रयत्नः बाह्य प्रयत्नः कुत्र भवति बाह्य प्रयत्न is even before the air reaches the back side of the tongue in the kanthasthana inside, actually not outside, inside, deep inside, voice box and all that. And once after that, once the vayu hits the back of the mouth and travels out, all that part is abhyantara prayatna. Abhyantara prayatna means inside that part of the inside that jihva part. Okay? That is all abhyantara prayatna. And outside that, whatever outside means before that, whatever happens in the voice box area part, that is bahya prayatna. Okay. Now, bahya prayatnas are of these different types. Now, this may be a little bit confusing, but we can just see that quickly. Bahya prayatna, they are actually categorized in a different ways. Okay? One simple thing we to identify is like alpa prana mahaprana. This we know, alpa prana mahaprana. Alpa prana varnaah vyanjaneshu santi. व्यञ्जनेषु केवलं व्यञ्जनेषु भवन्ति अल्पप्राणाः महाप्राणाः न तु स्वरेषु अल्पप्राण महाप्राण कथं भवन्ति अल्पप्राणस्य ककारस्य क ख क सो इफ यू लुक एट द चार्ट हियर कवर्गः अस्ति क ख ग घ ङ अत्र एतेषाम् उच्चारणस्थानं किम् अस्ति कवर्गस्य स्थानं किम् अस्ति स्थानं कण्ठः so and these are all sprushtaah. But if you look at each column प्रत्येकं स्तम्भं प्रतिस्तम्भं पश्यामस्ते चेत् तत्र बाह्यप्रयत्नस्य विषयः आगच्छति. So if you look at just ka ka ga ga, they are all sthanam samanam and they sarvesham prayatnah samanah, सर्वे स्पृष्टाः सन्ति, राइट. प्रयत्न इत्युक्ते आभ्यंतर प्रयत्नः समानः स्पृष्टः, परन्तु प्रत्येकम् अत्र स्तम्भः अस्ति तस्य बाह्य प्रयत्नः भिन्नः अस्ति. देयर एक्सटर्नल एफर्ट इज डिफरेंट बाय कॉलम्स, राइट. सो फॉर एग्जांपल क, इफ यू लुक एट क, फर्स्ट कॉलम क, that is alpa prana. If you see the last one here, alpa prana. Alpa prana, why is it called alpa prana? Prana means breath. Prana vayuhu. So tatra yatra swalpah pranah avashyakah tatra alpa prana iti tasya संज्ञा भवति. अल्प प्राण इति उच्यते. So kakarah compared to kha, kha इति उच्चारण काले अधिक वायुः आवश्यकः इति तस्य खकारस्य ख इति महाप्राणः इति उच्यते. ककार इज महाप्राण व्यंजनम एंड ककार इज अल्प प्राण व्यंजनम. ओके, अवगतम. यस्य व्यंजनस्य उच्चारण काले अधिक वायुः शक्तिः आवश्यकी अस्ति तस्य नाम महाप्राणः. यत्र अधिक वायुः अल्प वायुः आवश्यकः सः तद्व्यंजनम् अल्प प्राणः इति उच्यते. So that should be easy to identify, right? Ka, kha. So first column of all these ka, cha, ta, ta, pa. एतेषां अल्पप्राणत्वम् अस्ति, अल्पप्राणः. अनन्तरं द्वितीयः स्तम्भः क, ख, छ, ठ, थ, फ. एतेषाम् उच्चारणकाले अधिकवायुः आवश्यकः. सो ते किं भवन्ति? ते वर्णाः महाप्राणाः. अनन्तरं ग, ज, ड, द, ब.
एते वर्णाः पुनः अल्पवायुः। पुनः चतुर्थः स्तम्भः घ झ ढ ध भ, एते वर्णाः महाप्राणाः। पुनः पुनः ङ यण नाम अल्पप्राणाः, तत्र अधिकवायुः न आवश्यकः। ङ यण नाम इति एकः विभागः। दिस् इस् one type of bahya prayatna, but this is not the only type of bahya prayatna vibhaga. Alpa prana, mahaprana is one type of category of categorization, one type of dividing the, identifying the bahya prayatna. But there are other types of bahya prayatna also. Like what? You take vivara samvara. Vivara samvara means inside, or you take the number 3. Number 3, what is that? Shwasanada, correct? Shwasanada. Shwasanada. Breath and sound. Shwasanada. Or you can also think of nada means, you generally know, nada means resonance. Like the yada ghanta nada bhavati, ghanta nada. Or when we hit a metal with a coin, right? How the sound comes, that is a ghanta nada type, nada, resonating sound. But shwasa tasya viparita, opposite. Means when you hit a coin on a wooden surface, so like this, so it doesn't sound like a resonance, ghanta. Right? So there is a difference. It is like a muted sound, shwasa. Nada is like a resonating sound. So if you look at these ones, again these vyanjanani, kutra kutra nadah bhavati, nadasya anubhava bhavati, kutra kutra na bhavati iti चिन्तयन्तु अनुभवन्तु। यथा हस्तं कथम् अनुभवः करणीयः? हस्तं तत्र कंठं परितः तत्र योजयतु हस्तं। Put your fingers around your neck. Yeah? No, don't press too hard, but so put it around it, and then see the difference when you say ka, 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 and ga, ga, ka, ga, ka, ga. I'll have to excuse myself. Yeah. So I'm going to stop also. Ka, yeah. Dhanyavad. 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 Ka, ga. So what is the difference? So when you say ka, first and the third column, ka, ga. Ka, ga. Tasya uच्चारणकाले किं भवति? Similar, स्थानं समानं, परन्तु when you say, for example, padam पश्यन्तु, अत्र वदामः कदा इति पदम् अस्ति, क तत्र ककार अस्ति, कदा, क, अथवा क ग इति एव वदतु, क ग. So put your fingers around the neck and say ka ga. So किं भवति? यदा ग comparatively, relatively, यदा ग अस्ति, गकारस्य उच्चारणं भवति तदा रिजोनेन्स् भवति कंठे, कंठस्य कंपनं भवति तत्र। क इति वदामश्चेत् तथा कंपनं न भवति। क ग किञ्चित् घण्टानादेव कंपनाः, तरङ्गाः अधिका भवन्ति गकारस्य उच्चारणे। क ग क ग। इत्येव भेदः। यदा गकार ग तृतीयस्तम्भस्य उच्चारणकाले नादः भवति, कंठस्थाने नादः भवति, नाद इत्युक्ते कंपनं भवति, अधिकं कंपनं भवति। तदुच्यते नादप्रयत्नः इति। नादप्रयत्नः इति अस्ति खलु, इति नादप्रयत्नः, बाह्यप्रयत्नः, नादप्रयत्नः। यदा कंपनं न भवति, क इति प्रथमस्तम्भः, क तथा कंपनं न भवति, तत्तु श्वास इति उच्यते, श्वास नाद।
श्वासप्रयत्न इत्युक्ते कम्पनं नास्ति, नादप्रयत्न इत्युक्ते कम्पनम् अधिकं भवति, ग इति भेदः। अद्य विरमामः। आम्।